अवतु प्रसन्नं प्रचन्द्रमण्डले विधिशङ्करेन्द्रवनिताधिरचिते वृषशैलनाथ दैते दयानिधे अत्यादिसप्तऋषयसमुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगहस्तयुतं तपन्ना शेषाद्रिशेखरविभो तव सुप्रभातम् पञ्चाननाशनवशङ्कमासमान्या दैविक्रमादिचरितुं विबुधास्तु वन्ति भाषापतिपरतिवासरशुद्धिमालात् शेषाद्रिशेखरविभो तव सुप्रभातम् ईषत्तफुल्लसरसीरुहनारिकेलपूगल्पुमानि सुमनोहरबालिकानाम् आवातिमन्दमनिलस्य दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम् उन्मीलनेत्रैव मुक्तमपञ्चरस्था पात्रावशिष्टकरलीफलपायसानि भुक्त्वा सलीलमधुकेशशिखां पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम् तन्त्रीप्रकर्षमधुरस्वरया विपञ्च्या गायं गणन्दचरितं तव नारदम् वाचा समक्रमसत्कृतचारुरम्यं शेषाद्रिशेखरविभो तव सुप्रभातम् गावलीचमकरन्दरसान्वितशङ्कालवेदलहजैसरसेवनाय दिव्याद्रिपादसरसीकमलोदरेभ्यः शेषाद्रिशेखरविभो तव सुप्रभातम् योषागणेन वरवर्तिविनद्यमाने घोषालयेषु दधिमन्तरतीव्रघोषा रोषाद्गलिं विदधते रघुपश्च पुंहा शेषाद्रिशेखरविभो तव सुप्रभातम् पद्मेशमित्रशतपत्रदलानि वर्गाः भर्तुं श्रियं कुवलयस्य निजान्तलक्ष्म्या गीरीनिनादमिव विप्रतितीव्रनादम् शेषाद्रिशेखरविभो तव सुप्रभातम् श्रीमन्नभीष्टवरदाखिललोकबन्धो श्रीनिवासनवरेकदयैक
विहगराज नागादिराज गजराज हयादिराजा स्वस्वादिकारमहिमादिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् सूरीजुभौममुदवात्पदिकाभिषं विसर्वान्केतुविषत्परिषत्प्रधानाः सत्ता सदा सचरमावलि दासदासा श्रीवेङ्कटाचलपते तव सुप्रभातम् तत्त्वादमूलिभरितस्फुरितोत्तमाङ्गाः सर्गापवर्गनिरपेक्षनिजातरङ्गाः कल्पागमाकलकया गुणतां नमन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् त्वत्कोकुलाग्रजिगराणि निरीक्ष्यमाणाः सर्गापवर्गपदवीं परमाश्रयन्तः मध्यामनुष्यभुवनेपतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीभूमिनायकदयादिगुणामृतान्ते देवादिदेव जगते शरण्यमूर्ते श्रीमन्ननन्दकरुणादिविरचिताग्रे श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचित्तशरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम् कन्दर्पदर्पहरसुन्दरहृद्यमूर्ते कान्ताकुशाकुरुहकुन्मललोलदृष्टे कल्याणनिर्मलगुणाकर दिव्यगीते श्रीवेङ्कटाचलपते तव सुप्रभातम् वीणाकृते कमलकोलनसिंहवर्णं स्वामिं परश्वततपोधनरामचन्द्र शेषाचलं यदुनन्दनगर्गिरूपा श्रीवेङ्कटाचलपते तव सुप्रभातम् लीलारवन्दनरसारसुगन्धितीर्थं धन्यं वियत्सरितिरेव हृदेषु पूर्णम् धृत्वादिवैदिकशिखामणयः प्रतिष्ठा तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् भास्वानुदेति विगजानि सरोरुहानि सम्पूरयन्ति निनदैत्यकुमुद्विहङ्गाः श्रीवैष्णवासततमर्जितमुन्मनास्ते धामाशयन्ति तव वेङ्कट सुप्रभातम् ब्रह्मादयस्सुरवर
श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकसुभूविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गारमङ्गलाभरणात्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद् वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् आकाशतत्त्वमशान्तमात्मनामनुपश्यताम् अतभ्यहृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायस्त्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद् वेङ्कटेशाय मङ्गलम् लयामृततरङ्गिन्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् सत्पुरुषामरहेतीनां सुषमावहमूर्तये सर्वातिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिमानसवासिने श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरे मदाचार्य पुरोगमैः सर्वैश्च पूर्वैरचार्य सत्कृतायास्तु मङ्गलम् श्रियकान्ताय कल्याणनिधये निधयेऽखिलां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकसुभूविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गारमङ्गलाभरणात्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद् वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे
హలో ఫ్రెండ్స్, ఈరోజు నాకు మనస్ఫూర్తిగా వెంకటరమణ పూజ అయ్యింది. ఇవాళ 5 అయ్యింది టైము. 5 గంటలకల్లా పూజ అయిపోయింది. లైక్ చేయండి, షేర్ చేయండి, ఓట్ వేయండి, మర్చిపోకండి. మీ అందరికీ గుడ్ మార్నింగ్. మీ అందరికీ ఆ దేవుడు చల్లగా చూడాలి మిమ్మల్ని. మాకైతే శుభ్రంగా నాకు పూజ అయిపోయిందండి. ఆ పూజ 7 వారాల పూజ వాళ్ళకి 4 వారాలు పూర్తి అయింది. ఈ 4 వారాలు సక్సెస్ అయ్యింది శుభ్రంగా, సంతోషంగా. ఏడుకొండలవాడు వెంకటరమణమూర్తి మమ్మల్ని చల్లగా చూసి, మా పిల్లల్లో చల్లగా చూసి, అందరినీ కూడా ప్రపంచం మీద అందరినీ పిల్ల పాపలతో చల్లగా ఉండాలని నేను కోరుకుంటున్నాను. ఆ దేవుడు చల్లగా చూడాలని నేను కోరుకుంటున్నాను. మీరు కూడా చక్కగా ప్రార్థన చేసుకోండి. పిల్లల కోసం కానీ, పెళ్ళిళ్ళ కోసమే కానీ, చదువుల కోసం కానీ, దేనికైనా చేసుకుంటే చాలా మంచిది. వెంకటరమణమూర్తి గారు బాగా మనల్ని ఆశీర్వదిస్తాడు. మన పిల్ల పాపలు చల్లగా కాపాడుతాడు, మనల్ని కాపాడుతాడు. కాబట్టి మీరు